धन्वाध्वन्यस्य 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 धारासलिलं धारासलिलं धारासलिलम् इव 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 धनं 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 दुर्गतस्य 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 इव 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 दृष्टिः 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 जात्यन्धस्य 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 इव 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 पङ्गोः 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 पदविहृतिः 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 इव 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 प्रीणनी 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 प्रेमभाजाम् प्रेमभाजां प्रेमभाजां पत्युर्मायाः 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 क्रियायां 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 प्रकट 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 परिणतिः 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 विश्वरक्षाक्षमायां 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 मायां मायां मायाम् आयामिनीं आयामिनीम् आयामिनीं वह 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 त्रुटयत् त्रुटयतु त्रुटयतु महती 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 नेमिः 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 अस्त्र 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 ईश्वरस्य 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 धन्वाध्वन्यस्य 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 धारा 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 सलिलमिव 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 धनं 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 दुर्गतस्येव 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 दृष्टिः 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 जात्यन्धस्येव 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 पङ्गोः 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 पदविहृतिरिव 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 प्रीणनी प्रेमभाजाम् प्रीणनी प्रेमभाजां प्रीणनी प्रेमभाजां पत्युर्मायाः क्रियायाम् पत्युर्माया क्रियायां पत्युर्माया क्रियायां प्रकटपरिणतिर्विश्वरक्षाक्षमायाम् प्रकटपरिणतिर्विश्वरक्षाक्षमायां प्रकटपरिणतिर्विश्वरक्षाक्षमायां मायाम् आयामिनीं वह मायाम् आयामिनीं वह मायाम् आयामिनीं वह त्रुटयतु महती नेमिरस्त्रेश्वरस्य त्रुटयतु महती नेमिरस्त्रेश्वरस्य त्रुटयतु महती नेमिरस्त्रेश्वरस्य धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतस्येव दृष्टिः धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतेस्येव दृष्टिः धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतेस्येव दृष्टिः जात्यन्धस्येव पङ्गोः पदविहृतिरिव प्रीणनी प्रेमभाजाम् जात्यन्धस्येव पङ्गोः पदविहृतिरिव प्रीणनि प्रेमभाजां
जात्यन्धस्येव पङ्गोः पदविहृतिरिव प्रीणनि प्रेमभाजाम् पत्युर्मायाः क्रियायां प्रकटपरिणतिर्विश्वरक्षाक्षमायाम् पत्युर्मायाक्रियायां प्रकटपरिणतिर्विश्वरक्षाक्षमायां पत्युर्मायाक्रियायां प्रकटपरिणतिर्विश्वरक्षाक्षमायाम् मायाम् आयामिनीं वः त्रुटयतु महती नेमिरस्त्रेश्वरस्य मायाम् आयामिनीं वः त्रुटयतु महती नेमिरस्त्रेश्वरस्य मायाम् आयामिनीं वः त्रुटयतु महती नेमिरस्त्रेश्वरस्य धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतस्येव दृष्टिः जात्यन्धस्येव पङ्गोः पदविहृतिरिव प्रीणनी प्रेमभाजाम् पत्युर्मायाः क्रियायां प्रकटपरिणतिर्विश्वरक्षाक्षमायाम् मायाम् आयामिनीं वः त्रुटयतु महती नेमिरस्त्रेश्वरस्य